हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 37तमं दिनम्। अस्यां गुरुपूर्णिमायां गुरुवासिषे वयं प्रार्थयामहे। अत्र जष्टुवम् इति स्वीकुर्मः चेत् अष्टाध्यायीं वयं पश्यामः चेत् तत्र सूत्रद्वयमेव वर्तते जष्टुवविधानार्थं। जलां जशोन्ते तथा जलां जषि इमे द्वे एव सूत्रे भवतः एकं सूत्रं पदान्ते जष्टुवविधानार्थं भवति, अपरं सूत्रम् अपदान्ते जष्टुवविधानार्थं भवति। अत्र अपदान्ते जष्टुवविधानार्थं यत् सूत्रमस्ति तत् सूत्रम् अस्माभिः पूर्वमेव पठितं। प्रायशः यदि भवन्तः स्मरन्ति कुत्र अस्माभिः पठितम् इति एकवारं चाट् मध्ये प्रेषयन्तु। अनन्तरं पदान्ते जष्टुवम् एतत् सूत्रं जलां जशोन्ते एतत् सूत्रं हल् सन्धि प्रकरणस्य प्रथमं सूत्रं भवति। इत्युक्ते कः अर्थः? अत्र किमपि हल् सन्धि कार्यं भवतु तत्र प्रथमं कार्यं जष्टुवं भवितुम् अर्हति वा इति द्रष्टव्यम्। इत्युक्ते पदान्ते जष्टुवं भवति वा न वा तद् दृष्ट्वा एव अन्यानि कार्याणि अस्माभिः करणीयानि। अवगम्यते इति मन्ये। अतः प्रथमं कार्यं यत्किमपि भवतु, अत्र चत्वं वा ष्टुत्वं वा परसवर्णादेशः वा पूर्वसवर्णादेशः वा किमपि कार्यं भवतु, सर्वेभ्यः पूर्वम् अस्माभिः करणीयं कार्यं जष्टुवम्। अत्र पदान्तजष्टुम् इति स्मर्तव्यम्। अत्र अपदान्तजष्टुम् इति यदस्ति तद् अत्र भवति, अनुनासिकात् परं भवति, चर्त्वात् पूर्वं भवति। परन्तु पदान्तजष्टुवं सर्वस्मात् पूर्वं भवति। अत्र जलां जशोन्ते एतत् सूत्रं प्रथमं भवति इति ज्ञातव्यम्। एकवारं सूत्रं पश्यामः। अस्तु, एतत् सरलं सूत्रं। यदि जलां जषि एतत् सूत्रम् अवगतवन्तः, अत्र एतत् सूत्रं सरलं भवति। प्रायशः अत्र विभक्ति सम्यक् न लिखिता इति मन्ये। अस्तु, जलामिति षष्टिबहुवचनान्तं रूपं, जश् एतत्तु प्रथमा एकवचनं बहुवचनं, अनन्तरम् अन्ते एतत्तु सप्तमी एकवचनान्तं रूपं। सो मया अत्र संख्याः असाधवः लिखिताः सन्ति। अस्तु, अत्र झल्, अत्र कः अर्थः? अत्र झलाम् इत्यत्र षष्टि विद्यते इति कारणेन षष्टिस्थानीयोग इत्यनेन सूत्रेण जल् स्थाने इति अर्थः गम्यते। अतः जल् वर्णस्य स्थाने इति अर्थः। पुनः जशः इत्यनेन तत्र प्रथमाविभक्तिः अस्ति इति कारणेन तत्र आदेशकार्यम् इति स्वीकर्तुं शक्नुमः। अन्ते नाम तत्र स्थानं, पुनः स्थानस्य बोधः भवति। यत्र पदस्य अन्ते झल् वर्णः भवति सः झल् वर्णः जश् वर्णः भवति इति अत्र सूत्रस्य अर्थः। अत्र झल् वर्णाः के सन्ति? अत्र वर्गप्रथमाः, वर्गद्वितीयाः, वर्गतृतीयाः, वर्गचतुर्थाः। अत्र वर्गपञ्चमान् विहाय अन्यानि सर्वाणि वर्गीयव्यञ्जनानि अत्र भवन्ति। तथा ऊष्मवर्णाः यथा शकारः, षकारः, सकारः, एते वर्णाः अपि तत्र भवन्ति। यदि एते वर्णाः पदस्य अन्ते भवन्ति तर्हि एतेषां स्थाने जश् वर्णाः भवन्ति। अत्र जश् वर्णाः के? वर्गतृतीयाः जश् वर्णाः भवन्ति। तत्र गकारः, जकारः, डकारः, दकारः, बकारः, एते वर्णाः अत्र पदस्य अन्ते। अत्र पदान्ते सर्वत्र जष्टुवं भवति इति ज्ञातव्यम्। अत्र यद्यपि तत्र पदस्य अन्ते यद्यपि परपदस्य आरम्भे खर्वर्णः वा अथवा कर्कशव्यञ्जनं वा किमपि वा भवतु, प्रथमं कार्यम् अस्माभिः जष्टुवं करणीयम्। अस्तु, इदानीं तत्र उदाहरणानि वयं पश्यामः। अत्र कथं भवति? झल् वर्णः पदस्य अन्ते भवति चेत् जशादेशः भवति इति ज्ञातं। तत्र
क्रमशः वयम् एकैकं वर्गं स्वीकृत्य वयं पठामः। अत्र कवर्गं स्वीकुर्मः चेत् कवर्गः इत्यत्र यत्र यस्मिन् पदे अन्ते कवर्गीयः वर्णः कश्चन भवति तत्र कथं जष्टुं भवति इति पश्यामः। अत्र वाक् इति वयं दृष्टवन्तः। अत्र वाच् इति प्रातिपदिकम्, अत्र चकारान्तं प्रातिपदिकमिदं, तस्य चकारस्य ककारादेशः भवति चोः कुः इत्यनेन। एतत् सूत्रं बहुवारम् अस्माभिः दृष्टम्। अतः चकारस्य ककारादेशः भवति। वाक् इति वर्गप्रथमः ककारः तत्र भवति वाक् इति। तत्र ककारस्य तत्सदृशः वर्गतृतीयः वर्णः ककारः। तत् कथं वयं ज्ञास्यामः? प्रायशः तत्र पूर्वमेव दृष्टवन्तः कथम् इकः स्थानीयन् इकारस्य इकारः तत् कथं भवति वयं दृष्टवन्तः। अत्र स्थानतुल्यत्वात् तथा प्रयत्नतुल्यत्वात् च तत्र ककारस्य तृतीयवर्णः गकारः आदेशः भवति इति ज्ञातम्। अनन्तरं हकारः अपि भवति। क्षम्यतां, मया अत्र त्यक्तं। हकारः अपि भवति। शकारः, शकारः, सकारः, हकारः। अस्तु, इदानीं तथा बिषज् इति जकारान्तं प्रातिपदिकम्। अत्र एकं स्मर्तव्यं। जकारान्तस्य प्रातिपदिकस्य बिषज् प्रातिपदिकस्य चोः कुः इत्यनेन गकारादेशः भवति। अत्र वस्तुतः तत्र बिषग् इति गकारः एव अस्ति। अत्र जश्वर्णः एव अस्ति अन्ते। तथापि जलां जशवन्ति इत्यनेन पुनः तत्र कार्यं भवति। तेन गकारस्य गकारः एव आदेशः तत्र भवति। अतः बिषक् इत्येव रूपम्। अतः बिषक् इति पूर्वं बिषक् तत्र गकारः जश्वर्णः अस्ति इति कारणेन एतत् सूत्रं तत्र न भवति इति न। एतस्य कार्यम् अवश्यं तत्रापि भवति। अतः बिषक् इति रूपम्। पुनः दिक् इत्यत्र दिश् इति षकारान्तं प्रातिपदिकं। पुनः चोः कुः इत्यनेन तत्र ककारादेशः दिक् इति भवति। ककारस्य गकारादेशः जष्ट्वं तत्र भवति अनेन सूत्रेण। दिक् इति रूपं। पुनः तादृक् इत्यदपि तत्र रूपं भवति। अत्र प्रायशः भवद्भिः पृष्टं स्यात् यथा अत्र यदि वयं विभक्तिपाठं पश्यामः चेत् तत्र वाक्, वाचौ, वाचः इत्येवं पठितवन्तः। तत्र वाक् इत्यत्र रूपद्वयं प्रायशः अस्माभिः दृष्टं स्यात्। वाक् तथा वाग् एवं रूपद्वयं दृष्टं स्यात्। तत्र कथं तत्र पुनः कर्कषव्यञ्जनं कथं भवति चेत् अत्र अष्टाध्यायीक्रमे कथं भवति? प्रथमं सर्वस्यापि जष्ट्वं भवति। ततः परम् अग्रे चर्त्वप्रकरणं यदि गच्छामः तत्र चर्त्वं विकल्पेन अत्र भवति। अतः गकारस्य पुनः ककारादेशः विकल्पेन भवति अग्रे। तद्वयम् अग्रे पठिष्यामः। अतः एव तत्र रूपद्वयं भवति। वाक् तथा वाग् एवं रूपद्वयं भवति। वस्तुतः तत्र वाग् इत्येव प्रथमं स्थापनीयं। ततः परमेव वाक् इति विकल्पेन भवति। तथैव अत्र शास्त्रदृष्ट्या अवगन्तव्यं। परन्तु सर्वत्र अस्माभिः वाक्, वाग्, वाचो, वाचः एवं वयं पठितवन्तः। अस्तु, इदानीं तत्र चवर्गस्य उदाहरणं न भवति एव। किमर्थं चेत् चोः कुः इत्यनेन तत्र वाक्, अत्र वाच् इत्यस्य चकारस्य ककारः भवति। बिषज् तत्र जकारस्य गकारः भवति। एवं सर्वत्र अपि चवर्गीयवर्णानां ककारादेशः चोः कुः इत्यनेन भवति। अतः तत्र अस्य सूत्रस्य सन्दर्भः नैव भवति। अतः कुत्रापि अनेन सूत्रेण चवर्गस्य जष्ट्वं नैव भवति। अतः तत्र किमपि उदाहरणं न दृश्यते। तद्वत् एव टवर्गस्य उदाहरणं लिड् इति एतत् उदाहरणम्। अत्र लिड् इति महाप्राणढकारः तत्र दृश्यते। तस्य जष्ट्वे कृते लिड् इति भवति। पुनः तवर्गस्य उदाहरणं तत् इति प्रातिपदिकं। तत् पुस्तकं तत्र तादृशं। तत्र तत् इति प्रातिपदिकं। तत्र पुनः तकारस्य दकारादेशः। पुनः रामात् तत्रापि तकारः, तकारस्य दकारादेशः। पुनः पवर्गस्य उदाहरणं त्रिष्टुप् तथा अनुष्टुप्। तत्र द्वित्रापि कर्कषव्यञ्जनं भवति। वर्गप्रथमः भवति पकारः, तस्य बकारादेशः त्रिष्टुप् अनुष्टुप् इत्येवम्।
पुनः शकारस्य उदाहरणानि न दृश्यन्ते यतः पुनः शकारस्य ककारादेशः भवति यथा दिश् इत्यत्र दिक् तादृश् इत्यत्र तादृक् एवं तत्र ककारादेशः भवति पुनः तस्य जष्टुम् अनेन भवति अतः शकारस्य अपि उदाहरणानि न दृश्यन्ते पुनः शकारस्य उदाहरणम् एकं दृश्यते षष् इति प्रातिपदिकं तस्य प्रथम एकवचनं रूपं स्वीकुर्मः षष् इत्येव भवति तत्र शकारः पदस्य अन्ते अस्ति इति कारणेन तत्र जष्टुवं भवति पुनः शकारस्य जश्वर्णः अत्र जश्वर्णः इति चेत् तत्र वर्गीयव्यञ्जनं किं भवितुम् अर्हति इति चेत् स्थानसाम्यात् तत्र डकारः टवर्गः अत्र तवर्गीयवर्णः तत्र भवितुम् अर्हति अतः तत्र डकारः तत्र भवति अतः षड् इति रूपम् पुनः तत्र सकारस्य उदाहरणानि न दृश्यन्ते किमर्थम् इति चेत् यत्र यत्र पदस्य अन्ते सकारः भवति सः सकारः विसर्गः भवति अग्रे यत्र वयं उदाहरणं मनस् इति स्वीकुर्मः चेत् मनस् इत्यत्र सकारः अन्ते अस्ति परन्तु तत्र विभक्तिपाठं पश्यामः चेत् मनः इति विसर्गः भवति तत्र सकारस्य स्थाने विसर्गः भवति यत्र यत्र सकारः पदस्य अन्ते भवति तत्र विसर्गकार्यं भवति अत्र सर्वदा विसर्गः भवति इति न तत्र अन्यानि कानिचन कार्याणि भवति यत्र क्वचित् रेपः भवति क्वचित् सकारादेशः भवति सकारः तथैव तिष्ठति एवं तत्र विसर्गकार्याणि भवन्ति अतः तत्र जष्टुं न भवति यदि तत्र जष्टुं भवति तर्हि सकारस्य दकारादेशः भवति तादृश कार्यम् अत्र अनेन सूत्रेण न भवति किमर्थं तत्र विसर्गकार्यं भवति इति कारणेन तत्र सकारस्य अपि उदाहरणानि न दृश्यन्ते तथा अग्रिमम् उदाहरणं हकारस्य भवति हकारस्य अपि तत्र होडः इत्यनेन तत्र ढकारादेशः भवति हकारः यत्र यत्र अन्ते भवति तत्र ढकारादेशः भवति वस्तुतः अत्र पश्यामः चेत् तत्र लिट् इति यदि अस्ति तत्र मूलरूपं पश्यामः चेत् लिह् इत्येव भवति तत्र हकारान्तमं रूपमेव तत्र भवति परन्तु हकारस्य ढत्वं भवति अतः लिट् इति वर्गचतुर्थः वर्णः ढकारः तत्र भवति पुनः वर्गचतुर्थस्य वर्गतृतीयादेशः अत्र जष्टुवसूत्रेण अनेन जष्टुवसूत्रेण भवति अतः लिड् इति रूपं भवति अतः हकारस्य अपि उदाहरणानि न दृश्यन्ते किमर्थं सर्वदा हकारः यदि पदान्ते भवति सः हकारः सर्वदा ढकारः भवति अतः हकारस्य अपि उदाहरणानि न दृश्यन्ते सकारस्य विसर्गकार्याणि भवन्ति इति कारणेन अत्र उदाहरणानि न दृश्यन्ते पुनः शकारस्य तथा चकारस्य च ककारादेशः भवति इति कारणेन अत्रापि उदाहरणानि न दृश्यन्ते अस्तु एतावता तत्र जलां जशोन्ते इत्यस्य अध्ययनं समापितं भवति ततः परं द्वितीयं सूत्रं तत्र जष्टुवस्य द्वितीयं सूत्रं भवति झलां जश् जषि इत्यत्र पदमध्ये यत्र यत्र झल् वर्णः जश् वर्णात् पूर्वं भवन्ति तत्र सर्वत्र जश् आदेशः भवति इति दृष्टवन्तः वयम् इत्युक्ते यत्र यत्र मृदुव्यञ्जनात् पूर्वं इत्युक्ते वर्गतृतीयाः वा वर्गचतुर्थाः वा तेभ्यः पूर्वं यत्र झल् वर्णः इत्युक्ते वर्गपञ्चमान् विहाय अन्यानि वर्गीयव्यञ्जनानि तथा ऊष्मवर्णाः हकारसहितम् ऊष्मवर्णाः यत्र भवन्ति तदानीं तत्र जश् आदेशः भवति इति अस्माभिः पूर्वमेव दृष्टम् अत्र केनापि न उक्तं कुत्र अस्माभिः पठितम् इति परन्तु अहं वदामि इकारचि इत्यत्र सुद्धिपासयः इत्यत्र अनचि च इत्यनेन धकारस्य द्वित्वं कृतम् अतः सु प्लस् धकारः प्लस् यकारः एवं स्थितिः तत्र पुनः तत्र धकारस्य जष्ट्वं भवति अतः सुद्धिपास्यः इति अन्तिमं रूपं भवति तत्र झलां जश् जषि एतत् सूत्रम् अस्माभिः पठितं तत्र अन्यानि अपि उदाहरणानि अस्माभिः दृष्टानि एकवारं यदि सन्देहः भवति एकवारं तत्र पुनः एकवारं गत्वा पश्यन्तु अत्र उदाहरणानि दोग्धुं बोद्धृ पुनः लब्ध मज्जति द्विध्वम् अनन्तरं ब्रद्क्य एतानि उदाहरणानि दृष्टवन्तः अत्र सर्वत्र अपि जष्ट्वं पदस्य मध्ये
भवति। अत्र इकानि च उदाहरणानि दध्यत्र पुनः सुध्युपास्यः अत्र उदाहरणानि दृश्यन्ते। अस्तु, एतावता तत्र जष्टुवं समाप्यते। सो प्रायशः अग्रिमकक्षायां वयं क्षुत्वं तथा ष्टुत्वम् एतद्वयं पठामः। अद्यतनसङ्क्षेपः अत्र हल् सन्धि प्रकरणं वयम् आरब्धवन्तः। तत्र सूत्राणि क्रमशः अष्टाध्यायी क्रमशः वयं पठामः, परन्तु प्रकरणानि वयं लघुसिद्धान्तकौमुदीक्रमेण पठामः। तत्र प्रथमं जष्टुवम् अस्माभिः दृष्टं झलां जशोन्ते इत्यनेन। तत्र पदान्ते झल् वर्णस्य जशादेशः भवति इति वयं दृष्टवन्तः। पुनः लघुपरीक्षायाः उत्तराणि अपि वयं परिशीलितवन्तः। अनेन अत्र पाठः समाप्यते प्रार्थनीयम्। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।